अथ नवमोऽध्यायः। यात्रोद्देशः। नामधारक उवाच। भगवानपि सन्न्यासं प्रगृह्य स्वजनिस्थलं कुतो यातोऽस्य शिष्यास्युः के किमकरोत्ततः। सिद्ध उवाच। महीं प्रदक्षिणीकृत्य प्रतिज्ञातानुसार्यजः मातरं द्रष्टुमाप्तो हि माता वन्द्यायतेरपि। शिष्या हि बहवो जाता बालः कृष्ण उपेन्द्रकः ज्ञानज्योतिः सदानन्दो माधवोऽहं च सप्तमः। सरस्वत्यन्तसंज्ञास्युरेते मुख्यास्तु भूरिशः आसन्नन्ये सतैः साकमाययौ स्वजनुस्थलं पितरौ प्रेक्ष्य बन्धूंश्च भगिनीमितरानपि तत्राददे विश्वरूपः पूजां प्रत्यालयं क्षणात्। पित्रार्चितममुं दृष्ट्वा प्राक्स्मृत्याम्बाब्रवीत् प्रिय मृत्योन्मुखीं कुपुत्रां मां यो रक्षच्छ्रीपदस्त्वयं मादृग्भवेत्सुत इति प्रतिज्ञातसुसिद्धये स्वदृगन्यसुताभावात् स्वयमेवाभवत्सुतः। श्रीपादमे त्वं न सुतोऽसि देव भवार्णवादुद्धर माहरेज लोकानुसारी खलु वर्तसे चेत् सम्बन्धमेनं स्मर पुत्रमातुः। कालदैवक्रियेशात्मद्रव्याङ्गास्वात्मवैकृताः तत्सङ्घातः प्रवाहोऽसौ त्वन्मायैतां निवारय। श्रीगुरुरुवाच। सन्न्यासी यत्कुले जातस्तरत्यपि तरिष्यति कुलैकविंशतिः पित्रोर्दुर्गताप्यमृतं लभेत्। जातोऽत्रायं हि सन्न्यासी भो मातस्तेऽथ किं वद। सम्पत्प्रजान्वितानां वः काश्यां मुक्तिर्भविष्यति। भगिन्युवाच। गतिर्मे काग्रतस्वामिन् भवसिन्धोर्बिभेम्यहं पापिष्ठां मोद्धर हरे सद्गुरुस्त्वं हि मे प्रभो। श्रीगुरुरुवाच। पतिसेवनमेवैकं तारकं नापरं स्त्रियाः पातिव्रत्यं भजततो भवाब्धेः पारमेष्यसि। दम्पत्योः प्राक्कृतं वैरं त्वया गौर्लत्तया हता अतः पत्युर्यति त्वं ते कुष्ठं चाङ्गे भविष्यतः। इति श्रुत्वातिखिन्नाभूत् तामाश्वास्याह सद्गुरुः। वार्धक्ये तु भयं तेस्तु नश्येन्मे दर्शनात् कुरुक्। इत्युक्त्वा तदनुज्ञातः स शिष्यो गौतमीं ययौ। या नीता गौतमेनेषाद्गोहत्याव्यपनुत्तये तामेत्याप्लुत्य भगवान् मुनिं माधवसंज्ञकं भक्तं गतागतान्मुक्त्वा स्तुतस्तेनाग्रतो गमत्। स शिष्योऽग्रे व्रजन् दृष्ट्वा
गङ्गायां मर्तुमुत्सुकं विप्रं गलशिलं कञ्चिदादिष्टैस्तं कृपानिधिः छात्रैरुद्धारितं दीनं शूलरोगाकुलं प्रभुः दयनीयतमं प्राह विधत्से साहसं कुतः विप्र उवाच किं करिष्यसि मां पृष्ट्वा मरिष्ये शूलकातरः कथं जीवामि रोगोन्नवैर्ययं दुस्सहः सदा प्राणोन्नं जीवनं चान्नं लयोन्नं जीवमन्नमुत उद्भवोन्नं कथं स्थेयमृतेन्नात्तन्मृतिर्वरम् भवान्तरेऽत्र वा नान्नं दत्तं पुण्यं न वा कृतं गोविप्रग्रासोपहृतो निन्दिताः पितरौ गुरुः नेषोर्चितो वा तिथयो हा पिताधिकृता द्विजाः मिष्टान्नं पितरौ त्यक्त्वा साकं भुक्तं स्त्रिया मया इति भात्यन्यथा नेदृक्कष्टं भो मय्युपस्थितं कृतो नान्योपकारो भूभारो मोघभवो भवम् श्रीगुरुरुवाच माभिर्दास्येन्न पथ्यं ते दिव्यौषधमहं भिषक् इत्युक्त्वा विरते तस्मिन् द्विज एकः समाययौ सायं देवाभिधः काञ्चीवासी कौण्डिन्यगोत्रजः सुदीनो यवनाधीनस्तमाह प्रणतं गुरुः मर्तुमिच्छति रुग्णोऽयं व्यथितो दिव्यमौषधम् दद्म्यस्मै त्वमपि ब्रह्मन् पथ्यं स्वाद्वन्नमर्पय सायं देव उवाच मासापक्षेण वाल्पान्नं भुङ्क्त आत्यन्तिकीं व्यथां स तदाप्नोत्यन्नदानाद्भवेद्धत्येति भाति मे श्रीगुरुरुवाच भिषक्तमोऽस्मि नाशङ्क्यं सापूपं देहि माशयुक् परमान्नं च पथ्यं माभिर्जानेरुक्प्रतिक्रियाम् सायं देव उवाच तथा कुर्यामपि भवान् सशिष्योऽङ्गीकरोतु मे भिक्षां गृहेऽस्मि ते शिष्यः प्रपन्नं शाधि मां गुरो इत्युक्तिं सौष्ठवौदार्यरम्यां श्रुत्वा तथेति तम् ऊचे ततः स शिष्यं तं द्विजो निन्ये निजालयम् चित्रितेऽलङ्कृते गेहे रङ्गवल्ल्यादिरञ्जिते स्वासनेषुपवेश्यैतानुपतस्थेऽङ्गनान्वितः सुपचारैः प्रपूज्येशं रौद्रैर्मन्त्रैश्च पौरुषैः नीराज्यश्रद्धया गीतस्तोत्रादिभिरतोषयत् गुरुपादोदकं तीर्थं भक्त्या सम्पूज्य मुक्तिदं पीत्वैनो हारिसस्त्रीकः शिष्यान् सर्वान् अपूजयत् अन्नं चतुर्विधं स्वादुसुरसं गव्यसंयुतं प्रादात्प्रकामं सर्वेभ्यो मधुरोक्त्यादरेण सह
भुक्त्वान्नं गुरुपङ्क्त्यां स भेजे रुग्णोऽप्यनामयम्। नेदं चित्रं हि यद्भक्ता घ्नन्त्युद्भवमहारुजम्। सततोऽसारसंसारनिर्विण्णो गुरुदर्शनात् भूत्वा क्षणादुदासीनः सर्वतो भजदच्युतम्। द्विजोऽपि भुक्तानाचान्तान् सूपविष्टान् सुगन्धिभिः पत्सेवनैश्चास्य वासैस्तोषयित्वा ब्रवीद्गुरुम्। अङ्घ्र्यब्जवन्दनात्तेद्य सफलं जन्म कर्म मे पितरोऽनुग्रहान्मुक्तास्तत्कृतार्थोऽस्मि निर्मलः। गङ्गापापं विधुस्तापं दैन्यं कल्पतरुर्हरेत् वायुस्थूलमिवैतत्ते दर्शनं हरति त्रयम्। साक्षी सर्वान्तरस्थस्त्वं परात्माधोक्षजोऽमलः रुरूपेणावतीर्णोऽसि साधूंस्त्रातुमजोऽव्ययः। देहि मे ते मलं दास्यं श्रद्धोपेतं कुलाय च याचेदो भगवन्नेको ममाधिस्तन्निशामय। यन्निघ्नोऽस्मि स वै हिंस्रो यवनो हन्ति भूसुरं प्रत्यब्दमाह्वयत्यद्य तदर्थमिति शुश्रुम। श्रीगुरुरुवाच माभिः क्रूरमपीदानीं यवनं याह्य संशयम् मुदैष्यस्यर्चितस्तेन तावत्तिष्ठामि मा शुचः। इत्याकर्ण्यापशङ्कं स ययौ यवनमञ्जसा शस्त्रैर्विप्रच्छिनत्तीति भ्रान्तोरं यवनस्तदा। तं तुष्ट्वा वस्त्रभूषार्थैः प्राह गच्छ सुखं द्विज। सायं देवोऽपि भीताधिर्हृष्टः श्रीगुरुमाययौ। सर्पोऽप्यद्याद्विराजोर्भं हरेर्वेभो गुरुप्रियं न क्षमोऽप्यन्तको द्रष्टुं यवनः किमुताल्पकः। दासोऽसीष्टं लभेत्ते मे द्व्यष्टाब्दैर्दर्शनं भवेत्। द्विजेत्युक्त्वा वैद्यनाथं गत्वान्तर्दध ईश्वरः। ईदृश्यो लौकिका लीलाः कृता भक्तिविधित्सया भजेयुर्मां कथमपि लोका इत्याशयोऽस्य तु। लोके प्रत्युपकारित्वं समीक्ष्य भगवान् विभुः लौकिकानन्दजनकां च मत्कृतिमिहाकरोत्। हेतुनानेन तल्लोका भजन्ति भगवत्पदम् भजनादेव निर्धूतमला यान्ति मुमुक्षुताम्। ततोऽभ्यासाच्च वैराग्यात् तं ध्यायन्त उपासते महाप्रसादोऽनेनैव लभन्ते सद्गुरोर्नताः। ऐक्यज्ञानं तदा लब्ध्वा महावाक्येन चात्मनोः शान्तिं विनिहता विद्यास्तत्संस्थां यान्ति ते ध्रुवाम्। प्रसन्नात्मानः प्रशान्ता निर्बन्धा द्वैतवर्जिताः स्वात्मा रामाश्चरन्त्यत्र जडोन्मत्तः
पिशाचवत् स्पर्शेक्षाकीर्तनादीनां सद्गुरोर्महिमात्वियान् स्नेहाद्वेषाद्भयाद्वायो धत्ते यत्र मनोचलम् तत्सारूप्यं सपेशस्कृध्यानात् कीट इवैत्यरम् इत्याद्या मार्गणोपाया हरेः स्युः सुलभा नृणाम् मृग्योऽसौ पुरुषेणैव बुद्ध्यादिगुणहेतुभिः नानुमानैरतो युक्त आत्मैवात्मगुरुः किल। नामधारक उवाच भूतेशोऽन्तर्दधे कस्मात् तेजस्वी भक्तवत्सलः शिष्यास्तस्थुस्तदा कुत्र तच्छ्रोतुं सादरोऽस्म्यहम्। सिद्ध उवाच सर्वे शिष्या भविष्याम इति मत्वा त्रयान्त्यतः मत्वा स्थेयं रह इति छात्रान् सद्गुरुरब्रवीत् लब्ध्वा द्विजत्वं संस्कारैर्ब्रह्मचारी पठन् त्रयीं द्वादशाब्दं कृतिसूत्रमेखलाजिनदण्डधृक् सायं प्रातः सकर्माग्निकार्यं भिक्षां चरन् गुरुं भजन् भक्त्या स्वपन्नन् हि याचितां गुरवेऽर्पयन् तद्दत्तभुग्लब्धविद्यस्नायाद्दत्त्वा वरं रति अनाश्रमी न तिष्ठेत भवेत् सप्रत्यवाय्यतः स्नातकस्तूद्वहेद्भार्यां गृह्यं परिचयेद्गृही पोष्यभृद्यज्ञकृद्वेदशास्त्रधर्मपरो भवेत् पुत्रार्पितश्रीर्भार्यायुगग्राम्यविषयो वने यतात्मा कृष्टपच्याशी यावच्छुद्ध्यन्तरं वसेत् स्वारोपिताग्निः स वानप्रस्थो भार्याज्ञया ममः प्रव्रजेद्यतिधर्मज्ञो विरक्तस्तु कुतोऽपि हि त्रिकालस्नायी सन्न्यासी न्यस्तसूत्रशिखैषणः जपभिक्षाटनध्यानशौचार्चनरतो वशी स्त्रीकथालौल्ययानाः स्वापखट्वा स्पृगात्मदृक् सद्वेणुमृद्दार्वलाभुमयभाजनदण्डधृक् सकृदन्याप्तसद्भिक्षा भुक्षान्तस्तत्त्वचिन्तकः तीर्थान्यटन् ऋते वर्षास्त्र्यहमेकस्थले वसन् स्थिरीकृतमनाः क्वापि ततस्तिष्ठन् सुखी भवेत् अशक्तस्तु महाक्षेत्रे हरिं ध्यायन् वसेत् सदा तस्मात् कृध्वं स्वाश्रमार्हं कृत्यं पातोऽन्यथा भवेत् इत्युक्त्वान्यान् प्रेरयित्वा गृहेभ्योऽजोऽब्रवीद्यतीन् काशीप्रयागो गया च श्रीरङ्गः पुरुषोत्तमः श्रीशैलो नैमिषारण्यं कुरुक्षेत्रं बदर्यपि गोकर्णः शङ्खकर्णश्च काञ्च्ययोध्या च गोकुलं मथुराद्वार्वती मायावन्तिका करवीरपूः गन्धर्वपूर्हरिहरक्षेत्रं
सद्देवकन्यका गुहाश्रमस्सेतुबन्ध इत्यादि क्षेत्रविस्तरः गङ्गा सरस्वत्यर्कोत्था विपाट पौष्णी मरुद्वृधा वितस्तासिक्न्यनेकास्या चन्द्रभागा पयस्विनी शरावती मधुमती रेवा गोदामरोद्भवा सरयूकौशिकी पूर्णा भीमा कृष्णामलापः कावेरी प्रवरा तुङ्गा क्षिप्रा तापी च वेदिका चर्मण्वती गण्डकीति पूर्वा नद्यो नदा अपि तत्सङ्गमा अप्यघघ्नास्तीर्थान्यन्यान्यनेकशः तीर्थानि गुरुसञ्चाराच्छश्वद्वादशसिन्धुषु प्रचरन्ति तदा तास्तु स्वर्णदीस्नानपुण्यदाः कृध्वं स्नानादिविधिवत् सर्वत्रात्र सरस्वपि ग्रीष्मे रजस्वला नद्यो यद्दीनेऽम्बुनवं तदा दशाहं नर्ते तीरस्थैः स्नानं मुख्यासु तुत्र्यहम् द्युरात्रमपि कूपादौ चरित्वैवं ततोऽखिलाः श्रीशैलं बहुधान्येऽब्धे यातयास्याम्यहं ह्यपि इत्युक्त्वा प्रेरयामास यात्राया अपि ते ययुः तत्रैव सद्गुरुपदपद्मालिरभवं त्वहम् यद्वर्जुनाभ्यां विद्योगौ प्राहैष प्राग्यथा तथा गुह्यौ मे प्राहते शिष्यविनीत कथयामि ते इत्युक्त्वा प्रणतायोचे सिद्धशिष्याय सत्तमः याभ्यां परं पुमान्याति स्वानन्दो वैष्णवं पदम् इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे यात्रोद्देशो नाम नवमः अवधूतचिन्तन श्रीगुरुदेवदत्त।